अथ चतुर्थोऽध्यायः। सूत उवाच अथ वैष्णवचित्तेषु दृष्ट्वा भक्तिम् अलौकिकीं निजलोकं परित्यज्य भगवान् भक्तवत्सलः वनमाली घनश्यामः पीतवासा मनोहरः काञ्चीकलापरुचिरो लसन्मुकुटकुण्डलः त्रिभङ्गललितश्चारु कौस्तुभेन विराजितः कोटिमन्मथलावण्यो हरिचन्दनचर्चितः परमानन्दचिन्मूर्तिर्मधुरो मुरलीधरः आविवेश स्वभक्तानां हृदयान्यमलानि च वैकुण्ठवासिनो ये च वैष्णवा उद्धवादयः तत्कथाश्रवणार्थं ते गूढरूपेण संस्थिताः। तदा जय जय रावो रसपुष्टैरलौकिकी चूर्णप्रसूनवृष्टिश्च मुहुशङ्करवोऽप्यभूत् तत्सभा संस्थितानां च देहगेहात्मविस्मृतिः दृष्ट्वा च तन्मयावस्थां नारदो वाक्यमब्रवीत् अलौकिकोऽयं महिमा मुनीश्वराः सप्ताहजन्योऽद्य विलोकितो मया मूढाः शठाये पशुपक्षिणोऽत्र सर्वेऽपि निष्पापतमा भवन्ति अतो नृलोकेन नु नास्ति किञ्चित् चित्तस्य शोधाय कलौ पवित्रम् अघौघविध्वंसकरं तथैव कथासमानं भुवि नास्ति चान्यत् के विशुध्यन्ति वदन्तु मह्यं सप्ताहयज्ञेन कथामयेन कृपालुभिर्लोकहितं विचार्य प्रकाशितः कोऽपि नवीनमार्गः। कुमारा ऊचुः ये मानवः पापकृतस्तु सर्वदा सदा दुराचाररता विमार्गगाः क्रोधाग्निदग्धा कुटिलाश्च कामिनः सप्ताहयज्ञेन कलौ पुनन्ति ते सत्येन हीनाः पितृमातृदूषकास्त्रिष्णाकुलाश्चाश्रमधर्मवर्जिताः ये दाम्भिकामत्सरिणोऽपि हिंसकाः सप्ताहयज्ञेन कलौ पुनन्ति ते पञ्चोग्रपापाश्छलछद्मकारिणः क्रूराः पिशाचा इव निर्दयाश्च ये ब्रह्मस्वपुष्टा व्यभिचारकारिणः सप्ताहयज्ञेन कलौ पुनन्ति ते कायेन वाचा मनसापि पातकं नित्यं प्रकुर्वन्ति शठायठेन ये परस्वपुष्टा मलिना दुराशयाः सप्ताहयज्ञेन कलौ पुनन्ति ते। अत्र ते कीर्तयिष्याम इतिहासं पुरातनं यस्य श्रवणमात्रेण पापहानिः प्रजायते। तुङ्गभद्रातटे पूर्वम् अभूत्पत्तनमुत्तमं यत्र वर्णाः स्वधर्मेण सत्यसत्कर्म तत्पराः आत्मदेवः पुरे तस्मिन् सर्वदेव विशारदः श्रौतस्मार्तेषु निष्णातो द्वितीय इव भास्करः भिक्षुको वित्तवान् लोके तत्प्रिया धुन्धुली स्मृता स्ववाक्यस्थापिका नित्यं सुन्दरेषु कुलोद्भवा लोकवार्तारता क्रूरा प्रायशो भोजल्पिका शूरा च गृहकृत्येषु कृपणा कलहप्रिया एवं निवसतोः प्रेम्णा दम्पत्यो रममाणयोः अर्थाः कामास्तयोरासन् न सुखाय गृहादिकं पश्चाद्धर्मा समारब्धास्ताभ्यां सन्तानहेतवे गोभूहिरण्यवासांसि दीनेभ्यो यच्छतः सदा धनार्धं धर्ममार्गेण ताभ्यां नीतं तथापि च न पुत्रो नापि वा पुत्री ततश्चिन्तातुरो भृशम् एकदा स द्विजो दुःखाद् गृहं त्यक्त्वा वनं गतः मध्याह्ने तृषितो जातस्तडागं समुपेयिवान् पीत्वा जलं निषण्णस्तु प्रजा दुःखेन कर्षितः मुहूर्तादपि तत्रैव सन्न्यासी कश्चिद् आगतः दृष्ट्वा पीतजलं तं तु विप्नो यातस्तदन्तिकं नत्वा च पादयोस्तस्य निःश्वसन् संस्थितः पुरः यतिरुवाच कथं रोदिषि विप्रत्वं का ते चिन्तावलीयसि वदत्वं सत्वरं मह्यं स्वस्य दुःखस्य कारणं। ब्राह्मण उवाच किं ब्रवीमि ऋषे दुःखं पूर्वपापेन सञ्चितं मदीयः पूर्वजास्तोऽयं कवोष्णमुपभुञ्जते मद्दत्तं नैव गृह्णन्ति प्रीत्यादेव द्विजातयः प्रजादुःखेन शून्योऽयं प्राणास्त्यक्तुम् इहागतः दिग्जीवितं प्रजाहीनं दिग्गृहं च प्रजां विना दिग्धनं चानपत्यस्य दिक्कुलं सन्ततिं विना पाल्यते या मया धेनुः सा वन्ध्या सर्वदा भवेत् यो मया रोपिता वृक्षः सोऽपि वन्ध्यत्वमाश्रयेत् यत्फलं मद्गृहायातं तच्च शीघ्रं विनश्यति निर्भाग्यस्यानपत्यस्य किमतो जीवितेन मे इत्युक्त्वा स रोदोच्चैस्तत्पार्श्वं दुःखपीडितः तदा तस्य तेश्चित्ते करुणाभूद्गरीयसी तद्भालाक्षरमालां च वाचयामास योगवान् सर्वं ज्ञात्वा यतिः पश्चात् विप्रमूचे सविस्तरं। यतिरुवाच मुञ्चा ज्ञानं प्रजारूपं बलिष्ठा कर्मणो गतिः विवेकं तु समासाद्य त्यज संसारवासनां शृणु विप्र मया तेद्य प्रारब्धं तु विलोकितं सप्तजन्मावधि तव पुत्रो नैव च सन्ततिः सगरो दुःखम् अवापाङ्गः पुरा तथा
रे मुञ्चाद्य कुटुम्बाशां सन्न्यासे सर्वथा सुखं। ब्राह्मण उवाच विवेकेन भवेत् किं मे पुत्रं देहि बलादपि नो चेत्यजाम्यहं प्राणास्त्वदग्रे शोकमूर्छितः। पुत्रादिसुखहीनोऽयं सन्न्यासः शुष्क एव हि गृहस्थः सरसो लोके पुत्रपौत्रसमन्वितः इति विप्राग्रहं दृष्ट्वा प्राब्रवीत् स तपोधनः। चित्रकेतुर्गतः कष्टं विधिलेखविमार्जनात् न यास्यसि सुखं पुत्रात् यथा दैव हतोद्यमः। अतो हठेन युक्तोऽसि ह्यर्थिनं किं वदाम्यहम्। तस्याग्रहं समालोक्य फलमेकं स दत्तवान्। इदं भक्ष्य पत्न्या त्वं ततः पुत्रो भविष्यति। सत्यं शौचं दया दानम् एकभक्तं तु भोजनं। वर्षावधि स्त्रिया कार्यं तेन पुत्रोऽति निर्मलः। एवमुक्त्वा ययौ योगी विप्रस्तु गृहमागतः। पत्न्याः पाणौ फलं दत्त्वा स्वयं यातस्तु कुत्रचित्। तरुणी कुटिला तस्य सख्यग्रे च रुरोधः। अहो चिन्ता ममोत्पन्ना फलं चाहं न भक्षये। फलभक्षेण गर्भः स्यात् गर्भेणोदरवद्वृद्धिता। स्वल्पभक्षं ततो शक्तिर्गृहकार्यं कथं भवेत्। दैवाद्धाटी व्रजेत् ग्रामे पलायेत् गर्भिणी कथं। सुखवन्निवसेत् गर्भस्तं कुक्षेः कथमुत्सृजेत्। तिर्यक्चेदागतो गर्भस्तदा मे मरणं भवेत्। प्रसूतौ दारुणं दुःखं सुकुमारी कथं सहे। मन्दायां मयि सर्वस्वं ननान्दा संहरेत्तदा। सत्यशौचादिनियमो दुराराध्यः स दृश्यते। लालने पालने दुःखं प्रसूतायाश्च वर्तते। वन्ध्या वा विधवा नारी सुखिनी चेति मे मतिः। एवं कुतर्कयोगेन तत्फलं नैव भक्षितं। पत्या पृष्टं फलं भुक्तं चेतीतयेरितम्। एकदा भगिनी तस्यास्तद्गृहं स्वेच्छया गता। तदग्रे कथितं सर्वं चिन्तेयं महती हि मे। दुर्बला तेन दुःखेन ह्यनुजे गर्वाणि किं। सा ब्रवीन् मम गर्भोऽस्ति तं दास्यामि प्रसूतितः। तावत्कालं स गर्भेव गुप्ता तिष्ठ गृहे सुखं। वित्तं त्वं मत्पतेर्यच्छ स ते दास्यति बालकं। षाण्मासिको मृतो बाल इति लोको वदिष्यति। तं बालं पोषयिष्यामि नित्यम् आगत्य ते गृहे। फलमर्पयधेन् वै त्वं परीक्षार्थं तु साम्प्रतं। तत्तद् आचरितं सर्वं तथैव स्त्रीस्वभावतः। अध कालेन सा नारी प्रसूता बालकं तदा। आनीय जनको बालं रहस्ये धुन्दुलिं ददौ। तया च कथितं भर्त्रे प्रसूतः सुखमर्भकः। लोकस्य सुखमुत्पन्नम् आत्मदेव प्रचोदयात्। तदौ दानं द्विजातिभ्यो जातकर्म विधाय च। गीतवादित्रघोषो भूत् तद्वारे मङ्गलं बहु। भर्तुरग्रे ब्रवीद्वाक्यं स्तन्यं नास्ति कुचे मम। अन्यस्तन्येन निर्दुग्ध कथं पुष्णामि बालकम्। मत्स्वसुश्च प्रसूताय मृतो बालस्तु वर्तते। तामाकार्यगृहे रक्ष सातिर्भं पोषयिष्यति। पतिना तत्कृतं सर्वं पुत्ररक्षणहेतवे। पुत्रस्य धुन्धुकारीति नाम मात्रा प्रतिष्ठितं। त्रिमासे निर्गते चाथ साधेनुः सुषुवेर्भकं। सर्वाङ्गसुन्दरं दिव्यं निर्मलं कनकप्रभं। दृष्ट्वा प्रसन्नो विप्रस्तु संस्कारान् स्वयमादधे। मत्वाश्चर्यं जनाः सर्वे दिदृक्षार्थं समागताः। भाग्योदयोऽधुना जात आत्मदेवस्य पश्यत। धेन्वा बालः प्रसूतस्तु देवरूपीति कौतुकं। न ज्ञातं तद्रहस्यं तु केनापि विधियोगतः। गोकर्णं तं सुतं दृष्ट्वा गोकर्णं नाम चाकरोत्। यत्कालेन तौ जातौ तरुणौ तनया बुभौ। गोकर्णः पण्डितो ज्ञानी धुन्धुकारी महाखलः। स्नानशौचक्रियाहीनो दुर्भक्षी क्रोधवर्धितः। दुष्परिग्रहकर्ता च शवहस्तेन भोजनं। चोरः सर्वजनद्वेषी परवेश्म प्रदीपकः। लालनायार्भकान् धृत्वा सद्यः कूपे निपातयत्। हिंसकः शस्त्रधारी च दीनान्धानं प्रपीडकः। चाण्डालाभिहतो नित्यं पाशहस्तश्वसङ्गतः। तेन वेश्याकुसङ्गेन पित्यं वित्यं तु नाशिकम्। एकदा पितरौ ताड्य पात्राणि स्वयमारहत्। तत्पिता कृपणः प्रोच्चैर्धनहीनो रुरोधः। वन्ध्यत्वं तु समीचीनं कुपुत्रो दुःखदायकः। क्व तिष्ठामि क्व गच्छामि को मे दुःखं व्यपोहयेत्। प्राणास्त्यजामि दुःखेन हा कष्टं मम संस्थितं। तदानीं तु समागत्य गोकर्णो ज्ञानसंयुतः बोधयामास जनकं वैराग्यं परिदर्शयन्। असारः खलु संसारो दुःखरूपे विमोहकः। सुतः कस्य धनं कस्य स्नेहवाज्ज्वलते निशं। न चेन्द्रस्य सुखं किञ्चिन् न सुखं चक्रवर्तिनः। सुखमस्ति विरक्तस्य मुनेरेकान्तजीविनः। मुञ्चाज्ञानं प्रजारूपं मोहतो नरके गतिः। निपतिष्यति देहोऽयं सर्वं त्यक्त्वा वृणं व्रज।
तद्वाक्यं तु समाकर्ण्य गन्तुकामः पिता ब्रवीत्, किं कर्तव्यं वने तात तत्त्वं वद सविस्तरम्। अन्धकूपे स्नेहपाशे बद्धः पङ्गुरहं शठः, कर्मणा पतितो नूनं मामुद्धर दयानिधे। गोकर्ण उवाच देहे स्थिमान् सरुधिरेऽभिमतिं त्यजत्वं, जायासुतादिषु सदा ममतां विमुञ्च। पश्यानिशं जगदिदं क्षणभङ्गनिष्ठं, वैराग्यरागरसिको भव भक्तिनिष्ठः। धर्मं भजस्व सततं त्यज लोकधर्मान्, सेवस्व साधुपुरुषान् जहि कामतृष्णाम्। अन्यस्य दोषगुणचिन्तनमाशु मुक्त्वा, सेवाकथारसमहो नितरां पिबत्वम्। एवं सुतोक्तिवशतोऽपि गृहं विहाय, यातो वनं स्थिरमतिर्गतषष्टिवर्षः। युक्तो हरेरनुदिनं परिचर्ययासौ, श्रीकृष्णमापनियतं दशमस्य पाठात्। इति श्रीपद्मपुराणे उत्तराखण्डे श्रीमद्भागवतमाहात्म्ये विप्रमोक्षो नाम चतुर्थोऽध्यायः। श्रीकृष्णार्पणम् अस्तु।